संभाषण संस्कृतं वार्तावाहिनी संभाषण संस्कृतं वार्तावाहिनी धन प्रेषण संख्या धन प्रेषण संख्या 984 984 1892 984 984 1892 अजंत स्त्रीलिंग शब्दाः अजंत स्त्रीलिंग शब्दाः भारतस्य प्रतिष्ठे द्वे भारतस्य प्रतिष्ठे द्वे अस्माकं देशस्य नाम भारतदेशः अस्माकं देशस्य नाम भारतदेशः एषः एकः बहुभाषाभाषी देशः अस्ति एषः एकः बहुभाषाभाषी देशः अस्ति अत्र बहवः प्रदेशाः सन्ति अत्र बहवः प्रदेशाः सन्ति येषु प्रदेशेषु बह्व्यः भाषाः व्यवहृताः भवन्ति येषु प्रदेशेषु बह्व्यः भाषाः व्यवहृताः भवन्ति प्राचीनकाले अस्य देशस्य भाषा संस्कृतम् एव आसीत् प्राचीनकाले अस्य देशस्य भाषा संस्कृतम् एव आसीत् संस्कृतभाषा भारतीयभाषाणां जननी अस्ति संस्कृतभाषा भारतीयभाषाणां जननी अस्ति अनया भाषया सर्वाः प्रान्तीयभाषाः अनुप्राणिताः प्रभाविताः च सन्ति अनया भाषया सर्वाः प्रान्तीयभाषाः अनुप्राणिताः प्रभाविताः च सन्ति इयं भाषा अतीव सरला मधुरा च अस्ति इयं भाषा अतीव सरला मधुरा च अस्ति श्रुतिः स्मृतिः उपनिषत् पुराणं दर्शनम् अन्यानि च शास्त्राणि संस्कृते एव रचितानि सन्ति श्रुतिः स्मृतिः उपनिषत् पुराणं दर्शनम् अन्यानि च शास्त्राणि संस्कृते एव रचितानि सन्ति श्रुतयः चतस्रः सन्ति ऋक् यजुः साम अथर्वा इति श्रुतयः चतस्रः सन्ति ऋक् यजुः साम अथर्वा इति श्रुतीनाम् आशयं स्मृतयः प्रतिपादयन्ति श्रुतीनाम् आशयं स्मृतयः प्रतिपादयन्ति यद्यपि बह्व्यः स्मृतयः सन्ति तथापि मनुस्मृतिः याज्ञवल्क्यस्मृतिः च इति द्वे स्मृतिः प्रसिद्धे स्तः यद्यपि बह्व्यः स्मृतयः सन्ति तथापि मनुस्मृतिः याज्ञवल्क्यस्मृतिः च इति द्वे स्मृतिः प्रसिद्धे स्तः संस्कृतं पठित्वा जनाः सात्विकाः भवन्ति संस्कृतं पठित्वा जनाः सात्विकाः भवन्ति अस्याः भाषायाः महत्त्वम् उपयोगितां च दृष्ट्वा अस्माकं पूर्वजैः अस्याः भाषायाः देवभाषा इति अपरं नाम विहितम् अस्याः भाषायाः महत्त्वम् उपयोगितां च दृष्ट्वा अस्माकं पूर्वजैः अस्याः भाषायाः देवभाषा इति अपरं नाम विहितम् संस्कृतं देवानां मानवानां च वाणी अस्ति संस्कृतं देवानां मानवानां च वाणी अस्ति पुरा उभयोः वाण्यौ समाने आस्ताम् पुरा उभयोः वाण्यौ समाने आस्ताम् पशूनां पक्षिणाम् अपि वाण्यः भवन्ति पशूनां पक्षिणाम् अपि वाण्यः भवन्ति परन्तु ताः वाण्यः मानवोच्चारित भाषावत् व्यक्ताः न भवन्ति परन्तु ताः वाण्यः मानवोच्चारित भाषावत् व्यक्ताः न भवन्ति अतः ताः वाण्यः भाषापदवाच्याः न सन्ति अतः ताः वाण्यः भाषापदवाच्याः न सन्ति शब्दराशिः भाषायाः तनुः भवति शब्दराशिः भाषायाः तनुः भवति संस्कृतभाषायाः शब्दसमृद्धिः तस्याः तनुम् अलङ्करोति संस्कृतभाषायाः शब्दसमृद्धिः तस्याः तनुम् अलङ्करोति प्रीतिः स्नेहः आशा तृष्णा आसक्तिः इत्येताः संसारे रज्जवः भवन्ति प्रीतिः स्नेहः आशा तृष्णा आसक्तिः
इत्येताः संसारे रज्जवः भवन्ति। संस्कृतभाषा निबद्धस्य दर्शनशास्त्रस्य ज्ञानेन सा रज्जुः शिथिला भवति। संस्कृतभाषा निबद्धस्य दर्शनशास्त्रस्य ज्ञानेन सा रज्जुः शिथिला भवति। भगवद्भक्तिः च अत्र साहाय्यं करोति। भगवद्भक्तिः च अत्र साहाय्यं करोति। संस्कृतवाङ्मये चतुर्दशानां भुवनानाम् उल्लेखः अस्ति। संस्कृतवाङ्मये चतुर्दशानां भुवनानाम् उल्लेखः अस्ति। वयं यस्मिन् लोके निवसामः तस्य नाम भूः अस्ति। वयं यस्मिन् लोके निवसामः तस्य नाम भूः अस्ति। अस्माकं संस्कृतौ सर्वाः भुवः कुटुम्बरूपाः भवन्ति। अस्माकं संस्कृतौ सर्वाः भुवः कुटुम्बरूपाः भवन्ति। वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति। वसुधैव कुटुम्बकम् इति अस्माकं संस्कृतेः बीजम् अस्ति। जन्मभूमिः अस्माकं कृते देवतावत् पूज्या वन्दनीया च भवति। जन्मभूमिः अस्माकं कृते देवतावत् पूज्या वन्दनीया च भवति। अत एव जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति उक्तिः बहुमान्या वर्तते। अतः एव जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति उक्तिः बहुमान्या वर्तते। संस्कृतं भारतीयसंस्कृतेः पोषकम् अस्ति। संस्कृतं भारतीयसंस्कृतेः पोषकम् अस्ति। संस्कृतं संस्कृतिः च भारतस्य अस्तित्वं महत्त्वं च दृढयतः। संस्कृतं संस्कृतिः च भारतस्य अस्तित्वं महत्त्वं च दृढयतः। अत एव सुष्ठु खलु उच्यते। अत एव सुष्ठु खलु उच्यते भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति। अत एव सुष्ठु खलु उच्यते भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति।